श्रीसुमध्वविजयः प्रथमः सर्गः। कान्ताय कल्याणगुणैकधाम्ने नवद्युनाथप्रतिमप्रभाय नारायणायाखिलकारणाय श्रीप्राणनाथाय नमस्करोमि। अनाकुलं गोकुलमुल्ललास यत्पालितं नित्यमनाविलात्म तस्मै नमो नीरदनीलभासे कृष्णाय कृष्णारमणप्रियाय। अपि त्रिलोक्या बहिरुल्लसन्ति तमो हरन्ति मुहुरान्तरं च दिश्याद्दशं नो विशदां जयन्ति मध्वस्य कीर्तिर्दिननाथदीप्तिं। तमोनुदानन्दमवापलोकः तत्त्वप्रदीपाकृतिगोगणेन यदाश्य सीतांशु भुवा गुरुंस्तान् त्रिविक्रमार्यान् प्रणमामि वर्यान्। मुकुन्दभक्तै गुरुभक्तिजायै सतां प्रसत्यै च निरन्तरायै गरीयसीं विश्वगुरोर्विशुद्धां वक्ष्यामि वायोरवतारलीलां। तां मन्त्रवर्णैरनुवर्णनीयां सर्वेन्द्रपूर्वैरपि वक्तुकामे संक्षिप्नुवाक्ये मयि बन्धबुद्धौ सन्तो गुणाढ्याः करुणां क्रियासुः। उच्चावचायेन समस्तचेष्टाः किं तत्र चित्रं चरितं निवेद्यं किन्तुत्तमश्लोकशिखामणीनां मनोविशुद्धे चरितानुवादः। मालाकृतस्तच्चरिताख्यरत्नेः असूक्ष्मदृष्टेः स कुतूहलस्य पूर्वापरीकारमतापरं वा क्षाम्यन्त मे हन्त मुहुर्महान्तः। श्रीवल्लभाज्ञां स सुरेन्द्रयाञ्चां सम्भाव्यतमां त्रिलोक्यां प्राणेश्वरः प्राणिगतप्रणेता गुरुः सतां केसरीणो गृहेभूत्। ये ये गुणा नाम जगत्प्रसिद्धाः यं तेषु तेषु स्म निदर्शयन्ति साक्षान्महाभागवतप्रबर्हं श्रीमन्तमेनं हनुमन्तमाहुः। कर्माणि कुर्वन् परमाद्भुतानि सभासु दैवीषु सभाजितानि सुग्रीवमित्रं स जगत्पवित्रं रमापतिं रामतनुं ददर्श। पादारविन्दप्रणतो हरीन्द्रः तदा महाभक्तिभराभिनुन्नः अग्राही पद्मोदरसुन्दराभ्यां दोर्भ्यां पुराणेन स पौरुषेण अधार्यशालावलीधारणेन व्यापादितेन्द्रप्रभवेन तेन प्राद्योतनी प्रीतीकृता निकामं मधुद्विषा सन्धिदिशेषवीरः। कर्णान्तमानीय गुणगृहीत्रा रामेण मुक्तो रणकोविदेन स्फुरन्नसौ वैरिभयङ्करोऽभूत् सत्पक्षपाती प्रदरो यथाग्रः। गोभिः समानन्दितरूपसीतः स्ववह्निर्दग्धपलाशिराशिः अहो हनुमन्नववारिदोऽसौ तीर्णाम्बुधिर्विष्णुपदेन नाम। अपक्षपाती पुरुषस्त्रिलोक्याम् अभोगभोक्ता पतगाधिराजं विश्वम्भरं बिभ्रतसौ जिगाय त्वरापराक्रान्तिषु चित्रमेतत्। निबद्धसेतुं रघुवंशकेतु भ्रूभङ्गसम्भ्रान्तपयोधिमध्ये मुष्टिप्रहारं दशकाय सीता सन्तर्जनाग्योत्तरमेषकोदात्। जाज्वल्यमानोज्ज्वलराघवाग्नौ चक्रेश सुग्रीवसुयायजूके अध्वर्यवं युद्धमुखे प्रतिप्रस्तात्र सुमित्रातनयेन साकम्। रामार्चनीयो नयतः प्रसूनं द्वाभ्यां कराभ्यामभवत्प्रयत्नः एकेन दोष्णा नयतो गिरीन्द्रं सञ्जीवनाद्याश्रयमस्य नाभूत्। स दारितारिं परमं पुमांसं समन्वयासीन्नरदेवपुत्र्या वह्निप्रवेशादिगतात्मशुद्धा विराजितं काञ्चनमालयेव। श्यामं स्मिताशं पृथुदीर्घहस्तं सरोजनेत्रं गजराजयात्रं वपुर्जगन्मङ्गलमेष दृग्भां चिरादयोध्याधिपतेः शिशेवे। राज्याभिषेके वशितेऽत्र सीता प्रेष्ठाय नस्तां भजतां दिशेति रामस्य वाण्या मणिमञ्जुमाला व्याजेन दीर्घां करुणां बबन्ध। हृदोरुसौहार्दभृतादिमौली न्यस्तेन हस्तेन दयार्द्रदृष्ट्या सेवाप्रसन्नोऽमृतकल्पवाचा दिदेशदेवः सहभोगमस्मै। प्रेष्ठो न रामस्य बभूव तस्मात् न रामराज्ये सुलभं च किञ्चित् त्वत्पादसेवारतिरेश नैच्छत् तथापि भोगान्ननु सा विरक्तिः। नमो नमो नाथ नमो नमस्ते नमो नमो राम नमो नमस्ते
पुनः पुनस्ते चरणारविन्दं नमामि नाथेति नमस्सरेमि। किं वर्णयामः परमं प्रसादं सीतापतेस्तत्र हरिप्रबर्हे उञ्चन्महीं नित्यनिषेवणार्थं स्वात्मानमेवैष ददौ यदस्मै। स्वानन्दहेतो भजतां जनानां मग्नः सदा रामकथासुधायाम् असाविदानीं च निषेवमाणो रामं पतिं किं पुरुषे किलास्ते। तस्यैव वायोरवतारमेनं सन्तो द्वितीयं प्रवदन्ति भीमं स्पष्टैवयं प्रीतिमतानिलेन नरेन्द्रकान्ता सुषवेत्र कुन्ती। इन्द्रायुधं हीन्द्रकराभिनुन्नं चिच्छेदपक्षान् क्षितिदारिणां प्राक् बिभेद भूभृद्व पुरङ्गसङ्गात् चित्रं सपन्नो जननीकराग्रात्। पुरे कुमारनरसान् विहारान् निरीक्ष्य सर्वानपि मन्दलीलः कैशोरलीलां हतसिंहसङ्गां वने प्रवृत्तां स्मरति स्म सूत्कः। भुक्तं च जीर्णं परिपन्तदत्तं विषं विषण्णो विषभृद्गणोतः प्रमाणकोटेः स हि हेलयागात् नेदं जगज्जीवनदेत्रचित्रम्। दग्धापुरं योगबलात् स निर्यन् धर्मानिवस्वान् सहजान ददानः अदारिभावेन जगत् सुपूज्यो योगीव नारायणमाससाद। समर्प्य कृत्यानि कृतीकृतानि व्यासाय भुम्ने सुकृतानि तावत् करिष्यमाणानि च तस्य पूजां सङ्कल्पयामास स शुद्धबुद्धिः। विष्णोः पदश्रिद्भगसन्निराशी क्षिप्तान्यपक्षी प्रकरः सुपक्षः ससोदरोत्थादित राजहंसः स राजहंसीमिव राजकन्याम्। इन्दीवरश्रीजयसुन्दराभं स्मेराननेन्दुं दयितं मुकुन्दं समातुलेयं कमलायताक्षं समभ्यनन्दत्सु चिराय भीमः। महागदं चण्डरणं पृथिव्यां बार्हद्रतं मंक्षु निरस्य वीरः राजानमत्युज्ज्वलराजसूयं चकार गोविन्दसुरेन्द्रजाभ्यां। दुःशासनेन कुलितान् प्रियायाः सूक्ष्मानरालानशितां च केशान् जिगांसया वैरिजनस्य तीक्ष्णः स कृष्णसर्पानिव सञ्चिकाय। जाज्वल्यमानस्य वने वनेलं दिदक्षतः पार्थिवसार्थमुग्रं सत्त्वानि पुंसां भयदानि नाशं वृकोदराग्नेर्गुरुतेजसापुमुः। भोगादिका भोगवतोरुणाक्षान् इतस्ततः सञ्चलतो धरेन्द्रे बहून् द्विजिह्वान्मणिमत्पुरोगान् असौ कटून् क्रोधवशान् जगान्। अथैष वेशान्तरभस्मलीनः क्रमेण वायुप्रभवः सुतेजाः रुद्धाखिलाशं मुखरं प्रचण्डं भस्मचकाराखिलकीचकौघम्। स कृष्णवर्ता विजयेन युक्तो मुहुर्महाहेतिधरो प्रदृश्यः भीष्मद्विजाद्यैरतिभीषणाभं विपक्षकक्षं क्षपयन् विरेजे। तरस्विनः प्रोच्चलितानधीरान् निर्दग्धपक्ष्मानतितीक्ष्णकोपान् स दार्तराष्ट्रान् बहुहेतिलीलो विनाश्य विश्वान् परया श्रियाभात्। कृष्णाङ्घ्रिपङ्केरुह भृङ्गराजः कृष्णामुखाम्बोरुह हंसराजः प्रजा सरोजावलिरश्मिराजः ससोदरो राजत वीरराजः। पौत्रे पवित्राह्वयजामि पौत्रे धरां निधायासुरधीषुतापं कीर्तिं त्रिलोक्यां हृदये मुकुन्दं भेजे पदं स्वं सहजैः स भीमः। विष्णोः पदान्तं भजतानिलेन घोरप्रघातैरति नाशितास्ते रसज्जिताश्चञ्चलवृत्तयोलं शोभां न भेजुः सुरवैर्वेगाः। एतत्प्रतीपं किल कर्तुकामाः नष्टौजसः सङ्कटमेवमाप्य मुकुन्दवैगुण्यकथां स्वयोग्यां काले कलावाकलयन्त तेलम्। यो भूरिवैरो मणिमान्मृतः प्राग् वाग्मी भूभूषुः परितोषितेशः स शङ्कराख्योऽग्रतलेषु जज्ञे स्पृधा परेऽप्यासुरी हासुरेन्द्राः। सान्याय्यमव्यक्तः हृदा खुभुग्व श्वावा पुरोडा शमसारकामः मणिस्रजं वा प्रवगोऽव्यवस्तः जग्राह वेदादिकमेष पापः। जनो नमेन्नापरतेति मत्वा षटश्चतुर्थाश्रमवेषभेजे पद्माकरं वा कलुषं चिकीर्षुः सुदुर्दमो दुष्टगजो विशुद्धम्।
अवैदिकं माध्यमिकं निरस्तं निरीक्ष्य सत्पक्षसपक्षपाती तमेव पक्षं प्रतिपादकोऽसौ नरूरुपन्मार्गमिहानुरूपम् असत्पदे संसदसद्विविक्तं मायाख्यया संवृतिमभ्यदत्त ब्रह्माप्यखण्डं बत शून्यसिद्धे प्रच्छन्न बौद्धोऽयमतः प्रसिद्धः यद्ब्रह्मसूत्रोत्करभास्करं च प्रकाशयन्तं सकलं स्वगोभिः अचूचुरद्वेदसमूहवाहं ततो महातस्करमेनमाहुः स्वसूत्रजातस्य विरुद्धभाषी तद्भाष्यकारोऽहमिति ब्रुवन् यः तं तत्कणाद्यो न तितिक्षति स्म स व्यासरूपो भगवान् क्षमाब्धिः निगमसन्मणिदीपगणोऽभवत् तदुर्वाग्गणपङ्कनिगूढभाः अविदुषामिति शङ्करताकरः स किल शङ्कर इत्यभिशुश्रुवे विश्वं मिथ्या विभुरगणगुणवानात्मनां नास्ति भेदो दैत्या इत्थं व्यततत गिरां दिक्षु भूयः प्रसिद्धिम् आनन्दाद्यैर्गुरुगुणगणैः पूरितो वासुदेवो मन्दं मन्दं मनसि च सतां हन्तनूनं तिरोभूत् इति श्रीमत्कविकुलतिलक श्री त्रिविक्रमपण्डिताचार्यसुत श्रीनारायणपण्डिताचार्यविरचिते श्रीमत्समद्विजये महाकाव्ये आनन्दाङ्के प्रथमः सर्गः आदितश्लोकाः।